ओम विश्वं विष्णु षट्करो भूत भव्य भवत प्रभु भूत कृत भूत भृत भावो भूतात्मा भूत भावनः भूतात्मा परमात्मा च मुक्तानां परम गतिम् अव्यय पुरुष साक्षी क्षेत्रक्षो अक्षय एव च योगो योग विदां नेता प्रधान पुरुषेश्वरः नरसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्व शिवः स्थाणु भूतादिनिधि अव्ययः संभावो भावनो भर्ता प्रभः प्रभु ईश्वरः स्वयंभू शंभु आदित्यः पुष्कराक्षो महासुवर्णः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेय ऋषिकेशः पद्मनाभो अमर प्रभुः विश्वकर्मा मनस्तष्ट्वा स्थिविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहत्याक्ष प्रत्यर्दिनः प्रभुतः त्रिकुकुमधाम पवित्रं मंगलम परम ईशानः प्राणधः प्राणो ज्येष्ठः श्रेष्ठः प्रजापति हिरण्यो गर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृति आत्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहं संवत्सरो सब्यालः प्रत्यक्षः सर्वदर्शनः अजः सर्वेश्वर सिद्धि सिद्धि सर्वादि अच्युतः वृषा कपिः अमेयात्मा सर्वयोग विनिश्चितः वसु वसुमना सत्यः समात्मा संमितः समः अमोघः पुण्ड्रीकाक्षो विश्वकर्मा विशाकृति रुद्रो बहुशिरा बभ्रु विश्वयोनिः शुचिश्रवः अमृत शाश्वत स्थाणु वरारोहो महातपः सर्वज्ञ सर्वविद भानु विश्वकसेनो जनार्दनः वेदो विद अवयंगो वेदांगो वेद विद कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यः चतुर्दष्टः चतुर्भुजः भ्राजिष्णु भोजनं भोक्ता सहिष्णु जदादजिज अनुभो विजता विश्वयोनि पुनर्वशोः उपेन्द्रो वामनः प्रणशु अमोघ शुचि ऊर्जितः अतीन्द्र संग्रह सर्गो घृतात्मा नियमो यमः वेद्यो वेद्य सदा योगी वीरहा माधवो मधु अति इंद्रियो महामायो महत्सहो महाबलः महाबुद्धि महावीर्यो महाशक्ति महाद्वितीय अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाद्रिघृत महेश्वासो महिर्भतः श्रीनिवासः सतां गति अनिरुद्ध महासुरानंदो गोविंदो गोविंदां पतिः मरीचः दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभ सुतपाः न पद्मनाभः प्रजापतिः अमृत्यु सर्वदृक्सिंह संधाता संधिमान स्थिरः अजो दुर्शमन प्रास्ता विष्णुतात्मा सुरारिहा गुरु गुरुत्तमो धामः सत्यः सत्य पराक्रमः निमिषो अनिमिषः श्रोवे वाचस्पति उदारधि अग्रणी ग्रामणी श्रीमान न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात आवर्तनो निवृत्तात्मा संवृत्तः संक्रमर्दनः अहं संवर्तको वह्नि अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधिक विश्वभुक् विभुः संकर्ता स्वीकृत साधु जहनु नारायणो नरः असंख्यो अप्रमयात्मा विशिष्ट शिष्ट कृत शुचि सिद्धार्थ सिद्ध संकल्प सिद्धद सिद्धादनः वृषाहि विषभो विष्णुः वृषपर्वा विशोदरः वर्धनो वर्धमानस्य विविक्तः श्रुतिसागरः सुभजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूप बृहद्रूपः शिविविष्टः प्रकाशनः ओजः तेजो धृतिधरः प्रकाशात्मा प्रतापनः वृद्धः स्पष्टाक्षरो मंत्रः चंद्रासुरो भास्करः द्वितीयः अमृतांशुद्भवो भानु शशिबिंदु सुरेश्वरः औषधं जगतः सेतुः सत्यधर्म पराक्रमः भूत भव्य भवतो नाथः पवनो पावनो अनलः कामः कामकृतः कांतः कामः कामप्रदः प्रभु युगाधिकृतः युगावर्तो नैकमायो महाशनः
अदृश्यो व्यक्तरूपश्च सहस्रजित अनन्तजितः इष्टो विशिष्टः शिष्टेष्ट शिखण्डी नहुषो वृषः क्रोधः क्रोधकृतकर्ता विश्वबाहो महीधरः अच्युतः प्रतिष्ठः प्राणः प्राणदो वासुवानुजः अपामनिधिरधिष्ठानः प्रज्ञप्तः प्रतिष्ठितः स्कंदः स्कंदधरो धुर्यो वज्रो वायुवाहनः वासुदेव विभः वासुभानुः आदिदेव पुरंद्रः अशोकः तारणः तारः शूरः शौरिः जनेश्वरः अनुकूलः शतावर्णत पद्मी पद्मनिभेक्षणः पद्मनाभोर्विन्दाक्षः पद्मगर्भः शरीरभृतः महर्धिरिद्धो वृद्धात्मा महाक्षो गरुध्वजः अतुलः सर्वो भीमः सम्यक्षो हविर्हरिः सर्वलक्षणलक्षणो लक्ष्मीवानः समिन्दुजः वीक्षरो रोहिता मार्गो हेतु दामोदरः सः महाधीरो महाभागो वेगवानः मिताशनः उद्भवः क्षोणभो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुह व्यवसानो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्धि परस्पष्टः तुष्टः पुष्टः सुभेक्षणः रामो विरामो वीर्यो मार्गो नेयो नेयो अनगयः वीरशक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षयः ऋतुसुदर्शनकालः परमेष्टिपनिग्रहः उग्रसंवत्सरो दक्षिणो विश्रामो विश्वदक्षिणः विस्तारः स्थारः स्थाणु प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्ण स्थविष्टो अभूधर्व युपो महामखः नक्षत्रनेमि नक्षत्री क्षमः क्षामः समीहनः यज्ञ इज्यो महचस्य क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुक्तमम् सुरतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृदः मनोहरोजित क्रोधो वीरबाहुर्वृतारणः स्वाप्नो स्ववशो व्यापी नैकात्मा नैककर्मकृतः वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुरु धर्मकृतधर्मी सदसक्षरम् अक्षरः अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गभस्तनेमि सत्वस्थ सिंहो भूतमहेश्वरः आदिदेव महादेवो देवोषो देवभृदगृह उत्तरो गोपीर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमको अमृतपः सोमः पूर्जितः पुरुषोत्तमः विनियोजयः सत्यसन्धोताशारः सात्वतां पतिः जीवो विनीता साक्षी मुकुन्दो अमितविक्रमः अवोनिधिरनन्तात्मा महोदधिशयो अन्तकः आहारः स्वाभाव्यो जितामित्र प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मो त्रिविक्रमः महर्षि कपिलाचार्यो कृतज्ञो मेदिनीपति त्रिपद स्त्री दशाध्यक्षो महासिंहः कृतान्तकृत महावारो गोविन्दः सुषेण कनकांगदी गुब्यो गंभीरो गहनो गुप्तश्चक्र गदाधरः वेदास्वांगवजितः कृष्णो दृढ़ संकर्षणो अच्युतः वर्णो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान भगवानंदी वनमाली भलायुधः आदित्यो ज्योतिरादित्यः सहिष्णु गति सप्तमः सुधन्वाखंड परशोर्दारुणो द्रविणप्रदः दिव्यस्पृक सर्वदृक् व्यासो वाचस्पतियो निजः त्रिशामाशां शाम निर्वाणं भेषजं भिषक संन्यासकृतः समः शांतो निष्ठा शांतिपरायणम् शुभांग शांतिदस्त्रष्टा कुमुदः कुवलेशयः गोहितो गोपीर्गोप्ता वृषभाक्षो विस्प्रियः अनिर्वर्ती निर्वृतात्मा संक्षिप्ता क्षेमकृत शिवः
श्रीवत्सवक्षावक्षिवासः श्रीपतिं श्रीमतांवरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वंगः शतानंदो गांधी ज्योतिर्गणेश्वरः विदितात्मा विधेयात्मा संकीर्तन संशयः उदीर्ण संवर्तः चक्षुरनिशः शाश्वतः स्थिरः भूषयो भूषणो भूर्तिर्विशोकः शोकनाशनः अर्चितमान अर्चित कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो अपृतिरथः प्रद्मिनो अमित विक्रमः कालनेमिहा वीरः शौरी सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश्वरः केशवः केशिहा हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देश्य वपुर्विष्णु वीरो अनंतो धनंजयः ब्रह्मणो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विवीर्धनः ब्रह्मविद ब्राह्मणो ब्रह्मी ब्रह्मणो ब्राह्मण प्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रमर्तु महायज्वा महायज्ञो महाहविः स्तव्यः स्तव्यप्रिया स्तोत्रं स्तुति स्तोतारन् प्रियः पूर्णपुर्येता पुण्यः पूर्णकीर्तिर्नाम यः मनोजवर्तिस्थकरो वसुरेता वसुप्रदः वसुप्रदो वसुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूति सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सूर्यान्मुनः भूतावासो वासुदेवः सर्वासुनलयो अनलः दर्पः दर्पदो दृप्तो दुर्धरो अप्था पराजितः विश्वमूर्ति महामूर्तिः दीप्तिमूर्तिः अमूर्तिमान् अनेकमूर्तिर्व्यक्तः सतमूर्ति शताननः ऐकोनैकसवकेकं यततत् पद्मनुत्तमं लोकबन्धु लोकनाथो माधवो भक्तवत्सलः सुवर्णो वर्णो हेमांगो वरांगः चंदनागधि वीरः विष्णुः शून्यो धीचिरा अचश्चलः अमानि मानदो मान्यो लोकस्वामी त्रिलोकधृत सुमेधा मेधजो मेधन्यः सत्यमेधाधराधरः तेजो वृषो धृतधरः सर्वशस्त्रभृतामूढः प्रग्रहो निग्रहो व्यग्रो नैकशृंगो गदाग्रज चतुर्मूर्ति चतुर्बाहुष चतुर्व्यूह चतुर्गति चतुरात्मा चतुर्भावो चतुर्वेद विदेकपात समावर्तो अनिवृत्तात्मा दुर्जयो दुरतिग्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहो शुभांगो लोकसारंगः सुतंतुस्तन्वर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतात्मः उद्भवः सुंदरः सुंदो रत्ननाभः सुलोचनः अर्को वाजसनः श्रृंगी जयन्तः सर्वविजयजयः सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महादेवो महागर्तो महाभूतो महानिधः कुमुदः कुन्दरः कुन्दः पर्यञ्जनपावनो अनिलः अमृतांशो अमृतवपुः सर्वज्ञ सर्वातोमुखः सुलभः सुव्रतसिद्धः शत्रुजित्रातृताप्नः निग्रोधो औदम्बरो अश्वत्थः चारुरान्ध्रातिनिषूदनः सहस्रार्ति सप्तजिव्यः सप्ताध्या सप्तवाहनः अमूर्तिरन्धो अचिन्त्यो भयकृत भयनाशनः अणुः बृहत्कृशः स्थूलो गुणोर्महान् अघृतः स्वघृतः स्वास्य प्राग्वंशो वशवर्धनः भारवृतकथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयतादमः अपराजितः सर्वशहो नियन्ता नियमो न यमः सत्यवान् सात्विक सत्यः सत्यधर्मपारायणः अभिप्रायो प्रियार्ह प्रियकृत प्रीतिवर्धनः विहाय सगर्तिर्ज्योति सुरुचिर्हुत भृगु विभु रविविरोचनः सूर्यः सविता रविलोचनः अनंतो हुत भुग्भोक्ता सुगतो नैकजोऽग्रजः
अनिर्विघ्नः सदार्मश्री लोकधिष्ठामद्युम्नः सनातनातनतम कपिलः कपिर्व्यः स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्री विक्रमूर्जित शासनः शब्दातिगः शब्दशः शिशिरः सर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणः चमिनावरः विदमत्तो पीतभय पुण्यश्रवणकीर्तिनः उत्तारणो दुष्कृत्यः पुण्यो दुःस्वप्नाशनः वीरः रक्षन्नः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्री जितमन्यो भयापयः चतुर्स्रो गम्भीरात्मा विदिशो व्यासदिशो दिशः अनार्दिर्भुर्भुवो लक्ष्मी शूरवीरो रुचिराङ्गदः जननी जन्म जन्मादि भीमो भीम पराक्रमः आधारनिलयो धाता पुष्पहासः प्रजाग्रह ऊर्ध्वग्भः सत्प्रथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत्य प्राणजीवनः तत्त्वं तत्त्वविदेत्कात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञशान्तकृत यज्ञगृहन्मन्नन् मन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्पष्टा चितिशः पापनाशनः शङ्खभृन्नन्दकी चक्री शाङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः ॐ नमः इति वनमाले गदीशार्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णु वासुदेवो अभिरक्षतु।